सर्वेभ्यः स्वागतम्। आरम्भं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। लोकस्य निन्दापूर्वकं त्यागः आचार्यैः विधीयमानः वर्तते। यावत्पर्यन्तम् अस्मिन् लोके दोषः अस्ति इति अस्माभिः न ज्ञायते अथवा एकेन साधकेन न ज्ञायते, सः साधकः इमं संसारं त्यक्तुं न इच्छति अथवा अस्मिन् संसारे मोहं न त्यजति। अतः मोहो नाम कः? मोहो नाम महामृत्युरेव। अतः स्वस्मिन् शरीरे वा स्वसम्बन्धिनां शरीरेषु वा धनेषु वा पशुषु वा गृहं यत्किञ्चिदपि अस्ति, इदं सर्वम् आसक्तिकरमिव लोके दृश्यते। किन्तु एतेषु आसक्तिं परित्यज्य भवति चेदेव मोक्षमार्गे अग्रे सर्तुं शक्यते इति एतावता आचार्यैः प्रयत्नः आरब्धः वर्तते। स एव च अनुवर्तते इदानीमपि। ह्यस्तनं श्लोकम् एकदा पठामि। मोहञ्जहि महामृत्युं देहदारसुतादिषु यं जित्वा मुनयो यान्ति तद्विष्णोः परमं पदम् इति अयं श्लोकः ह्यः जातः। तथा च एतेन श्लोकेन शरीरादिषु मोहः त्यक्तव्यः इत्यंशः बोधितः। इतः परं स्थूलशरीरस्य निरूपणं कुर्वन्ति। इदानीम् अयं शरीरः त्यक्तव्यः अथवा इदं शरीरं त्यक्तव्यम् इति आचार्यैः उक्तं, किन्तु अयं देहः कीदृशः वर्तते इति वक्तव्यं खलु। तदिदानीम् आरभ्यते। श्लोकं पाठयामि। भारती महोदय अनुवदन्ति वा? महोदय। त्वं मांसरुधिरस्नायु त्वं मेदो मज्जास्थिसङ्कुलम् पूर्णं मूत्रपरीशाभ्याम् स्थूलं निन्द्यमिदं वपुः। समीचीनम्। त्वं मांसरुधिरस्नायुमेदो मज्जास्थिसङ्कुलं पूर्णं मूत्रपुरीशाभ्यां स्थूलं निन्द्यमिदं वपुः। इदं वपुः यथा इदानीमेव उक्तवान्, शरीरस्य विषये वर्णना एव अस्मिन् एतेषु श्लोकेषु चलति। आदौ पदविभागं कुर्मः। अंमांसरुधिरस्नायुमेजोमज्जास्थिसङ्कुलं पूर्णं मूत्रपुरीशाभ्यां स्थूलं निन्द्यम् इदं वपुः इति पदविभागः। अत्र योजना कथमस्ति इति चेत् समानरूपेणैव अस्ति। शरीरस्य विषये वर्णनं चलति तथा। त्वं मांसरुधिरस्नायुमेदोमज्जास्थिसङ्कुलं मूत्रपुरीशाभ्यां पूर्णं निन्द्यम् इदं वपुः स्थूलम्। पश्यन्तु, अस्माभिः अयं विचारः अवगम्यते। शरीरे त्रिधा भेदः अस्माभिः पूर्वमपि दृष्टः। स्थूलशरीरं, सूक्ष्मशरीरं, कारणशरीरं। या मूला अविद्या वर्तते, अज्ञानं यदस्ति, तदेव मूलं कारणशरीरस्थाने तिष्ठति।
अनन्तरं दशभिः इन्द्रियैः युक्तं 17 अवयवैः आरचितं शरीरं सूक्ष्मशरीरम् इत्युच्यते। अन्यदस्ति सप्तभिः धातुभिः त्रिविधैः दोषैः त्रिभिः अग्निभिः एवं रूपेण युक्तं शरीरम् अस्ति स्थूलशरीरं, यत् सर्वेभ्यः दृश्यते। तदेव अत्र उच्यमानमस्ति। त्वङ्मांस रुधिरस्नायु मेजो मेदो मज्जास्ति संकुलम् इति एकमेव पदमस्ति। त्वक्च मांसश्च रुधिरञ्च स्नायुश्च मेदश्च मज्जा च अस्थि च त्वङ्मांस रुधिरस्नायु मेदो मज्जास्थयः एतेषां संकुलं त्वङ्मांस रुधिरस्नायु मेदो मज्जास्थि संकुलम्। एतेषां समूहः इत्यर्थः। एतेषां नाम केषां? त्वक्। त्वक् नाम अस्माकं बाह्यं चर्म, समग्रं शरीरम् अभिव्याहृत्य अभिव्याप्य यत् चर्म वर्तते, इदमेव त्वक् इत्यनेन विवक्षितम्। अनन्तरं मांसं, त्वचः अपेक्षया किञ्चित् अधः लेयर् मध्ये वर्तमानः शरीरस्य भागः मांसम् इति व्यवह्रियते। अनन्तरमस्ति रुधिरं। रुधिरं नाम रक्तं, रोहितं, ब्लड् इत्यादिभिः शब्दैः उच्यते। अनन्तरं स्नायुः, शरीरस्य अन्तः नलिकाः नालाः इव भवन्ति, नाड्यः इव भवन्ति, ताः स्नायवः इत्युच्यन्ते। अनन्तरं मेद। मेद नाम कन्नडभाषायां कोब्बु इत्युच्यते, अथवा कोलेस्ट्राल् इति यद् वदामः तदेव मेदः इति शब्देन विवक्षितम्। अनन्तरं मज्जा। मज्जा नाम मांसस्य अस्थिनः अनयोः मध्ये यः भागः भवति, किञ्चित् मृदुवपि भवति दृढमपि भवति, तादृशः भागः मज्जा इत्युच्यते। अनन्तरं वर्तमानः शरीरस्य अवयवः नाम अस्थि। अस्थि नाम अस्माभिः ज्ञायते बोन्, मूले इति कन्नडभाषायां वदामः, तत् अस्थि इति शब्देन विवक्षितम्। इत्थम् एतानि अङ्गानि मिलित्वा स्थूलं शरीरम् इति शब्देन व्यवह्रियन्ते। पश्यन्तु, त्वक्, मांसं, रुधिरं, स्नायुः, मेदः, मज्जा, अस्थि, इत्थं मिलित्वा सप्तधातवः इत्युच्यन्ते। सप्तभिः धातुभिः मिलित्वा यत् आकारविशेषः रच्यते, निर्मीयते, तदेव स्थूलं शरीरम् इत्युच्यते। इदञ्च स्थूलं शरीरं केन पूर्णम्? अमृतमस्ति वा इति चेत् न। इदं मूत्रपुरीषाभ्यां पूर्णमस्ति। वयम् अस्माकं जीवनं यापयितुम् अथवा इदं स्थूलशरीरं निर्वोढुम् अन्नं, जलम् इत्यादिकं सर्वं स्वीकुर्मः। तच्च अस्माभिः यः आहारः स्वीक्रियते, सः अन्तः पिष्टः पेशितः सन्, सम्यक् वर्धितः सन् मूत्रपुरीषादिरूपेण विभज्यते। तत्र कथम् अस्य सर्वस्यापि विभागः भवति इति अवलोकयामः चेत्, उपनिषत्सु छान्दोग्योपनिषदि एकः मन्त्रः अस्ति। एकं क्षणं वदामि। तत्र एकैकस्यापि कथं विभागः भवति, अशितं सर्वं कथं विभज्यते इति विभागः द्रष्टुं शक्यते। छान्दोग्योपनिषदि वर्तते अयं विचारः। छान्दोग्योपनिषदि 6 अध्याये अयम् अंशः वर्तते। तत्रापि 4थे कण्ठे वयं द्रष्टुं शक्नुमः। पंचमे खण्डे वर्तते। पश्यन्तु, अन्नम् अशितं त्रेधा विभज्यते। यत् वयं
अन्नम् अन्नमित्यनेन केवलम् अन्नमिति न, यत् यो यः पदार्थः घनः, यवः स्यात्, आढिक्यं स्यात्, यत्किञ्चित् घनरूपं पार्थिवः पदार्थः इति प्रतीयते, तत्सर्वं यदि वयं खादामः तस्य त्रिधा विभागः भवति। स्थविष्ठः भागः, मध्यमः भागः, अणुभागः इति। स्थविष्ठः भागः नाम स्थूलः भागः इत्यर्थः। वयं यद् अन्नादिकं खादामः तस्य स्थूलः भागः किं भवति इति चेत् तत् पुरीशं भवति। यदस्माभिः त्यज्यते, मलम् इति व्यवह्रियते, तद् पुरीशम् इत्युच्यते। अस्माभिः खादितस्य स्थविष्ठः स्थूलः भागः सः भवति। मध्यमः यः भागः भवति सः मांसं भवति। वयं यत् खादामः अन्नादिकं तस्य मध्यमः भागः मांसं भवति। यः कनिष्ठः अणुतमः भागः भवति स एव मनः रूपेण तिष्ठति। अतएव यदा अन्नादिकं खादामः उत्तमचिन्तनपूर्वकं खादामः, अथवा यदा परिवेशयामः उत्तमचिन्तनपुरस्सरं परिवेशयामः इत्यादि अस्माभिः श्रुतं स्यात्। कथाः अपि एतदादाय बह्व्यः सन्ति। अन्ततो गत्वा यादृशम् आहारं वयं स्वीकुर्मः तादृशं मनः निर्मितं भवति, अथवा मनः सपुष्टं पुष्टं भवति इत्यभिप्रायः। इति अन्नस्य विषये जातम्। आपः पीताः त्रिधा विधीयन्ते। जलात्मकाः आहारः यः अस्ति, अथवा जलात्मकं यद्यदस्ति यद्वयं पिबामः तदपि त्रिधा विधीयते। स्थूलरूपेण, मध्यमरूपेण, सूक्ष्मरूपेण। स्थूलरूपेण किं भवति इति चेत् तत्र श्रुतिः वदति आपः पीताः त्रेधा विधीयन्ते। तस्य यः स्थविष्ठः धातुः तत् मूत्रं भवति, यो मध्यमः तल्लोहितं, यः अनिष्ठः स प्राणः इति। यः प्रधानः भागः सः मूत्ररूपेण शरीरात् बहिर्गच्छति, किन्तु पीतासु अप्सु यः मध्यमः भागः भवति सः रक्तरूपेण परिणमते। पीताः आपः रक्तरूपेण परिणमन्ते, मध्यमः भागः। सूक्ष्मः भागः प्राणरूपेण परिणमते। अतः छान्दोग्योपनिषदि एका कथापि प्रसिद्धा। तत्र उद्दालकः श्वेतकेतुं वदति अन्नं विना 15 दिनानि भवतु इति। सः अन्नं विना 15 दिनानि भवति। तावत्पर्यन्तं तस्य किमपि भोजनादिकं नास्ति इति कृत्वा अधीतं सर्वं मनोरूपेण भवति खलु, सर्वं तत्सर्वं विस्मृतं भवति। किन्तु तावन्ति दिनानि अपि जीवनं रक्षितं, जीवस्तु रक्षणीयः, तावन्ति दिनानि सः जीवेत्, तर्हि सः किं कुर्यात् इति चेत् तदानीम् उद्दालकमहर्षिः वदति तं प्रति जलं पिबतु। 15 दिनानि अपि जलं पीत्वा शरीरस्य संरक्षणं करोतु। तेन तत्र स्पष्टं करोति आपः अपि यदि न पीयन्ते, जलमपि यदि न पीयते तर्हि मरणस्य सम्भवः स्यात्। अतः आपः प्राणरूपेण परिणमते अन्ततो गत्वा। अपाम् इत्युक्ते जलस्य सूक्ष्मः भागः। इत्थं जलस्य त्रिधा विभागः। अन्यदस्ति अग्नि सम्बद्धाः आहाराः, यथा घृतम्, अनन्तरं तैलसम्बद्धम्, एतादृशाः पदार्थाः किं भवन्ति इति चेत् तदपि त्रिधा विभज्यते। घृतादिकं यत् वयं खादामः तत्र घनिष्ठः स्थविष्ठः भागः अस्थि भवति। अस्थि नाम इदानीम् उक्तवान् बोन्, मूळे इत्यादिकं यद् उच्यते तत्। अत एव वयं लोके यदि बोन् पेन् अस्ति अथवा यस्य अवयवेषु दृढता नास्ति, सम्यक् स्निग्धः आहारः तेन स्वीकर्तव्यः, तैलांशयुक्तम् आहारं सः खादेत् इति वयं वदामः। तेनापि अस्माभिः अयमंशः अवगम्यते। मध्यमः यः भागः भवति सः मज्जारूपेण परिणमते। अनन्तरं यः कनिष्ठः भागः, अणीयान् भागः, सः वाग्रूपेण परिणमते। अतएव शास्त्रपरम्परायाम् अथवा ये वाग्व्यापारम् अधिकं कुर्वन्ति
विशेषेण छात्राः अध्यापकाः एते सर्वेपि घृतम् अधिकरूपेण सेवनं कुर्युः येन वाक् दृढा भवति समीचीना च भवति इदं सर्वं वयं लोकेऽपि अवगन्तुं शक्नुमः किन्तु अन्ततो गत्वा यदस्माभिः स्वीक्रियते तत्सर्वं परिणम्य अस्माकं देहे तदेव पूर्णं भवति इदं सर्वमपि अस्माकं कृते अनपेक्षितं किम् इति चेत् एतत् संसारे भवितुं तद्युज्यते किन्तु मोक्षमार्गे इदं सर्वं नापेक्षितम् अपि च लोके मूत्रं पुरीशम् इदं सर्वं निन्द्यस्थाने कोऽपि स्वस्य गृहे भवतु इति न इच्छति गृहात् बहिरेव इदं सर्वं क्षिप्यते तादृशम् अस्माकं स्थूले शरीरे अन्तः पूर्णरूपेण तदेव अस्ति इति आचार्याः अंशं बोधयन्तः स्थूलशरीरं कीदृशमस्ति किमर्थमस्य त्यागः कर्तव्यः इति चेत् इदम् आदेयं न इदं त्याज्यं यथा मूत्रपुरीशस्य त्यागं कुर्मः वयं तद्वदेव मूत्रपुरीशाभ्यां पूर्णम् इदं शरीरं वर्तते अतः इदं निन्द्यम् इदं स्वीकारार्हं न किन्तु निन्दनार्हम् अस्य ग्रहणमेव कर्तव्यं तादृशम् इदं स्थूलशरीरं वर्तते अतः इदं शरीरं त्यजतु इति वक्तुमिच्छन्ति इति वक्तुमेव अत्र स्थूलशरीरस्य निरूपणं कृतवन्तः अन्ततो गत्वा एकं स्थूलशरीरं नाम कथं भवति इति चेत् त्वचा मांसेन रुधिरेण स्नायुना मेधसा मज्जया अस्थिना मिलित्वा सप्तभिः धातुभिः युक्तं भवति संकुलं नाम गुरु गणः तादृशं मूत्रपुरीशाभ्यां युक्तं पूर्णम् इदं वपुः इति शब्दस्य शरीरम् इत्यर्थः इदमेव निन्द्यं सत् स्थूलम् इत्युच्यते एतावान् विचारः अत्र अस्मिन् श्लोके दर्शितः वर्तते एकदा योजनां पठामि त्वङ्मांसरुधिरस्नायुमेधो मज्जास्ति संकुलं मूत्रपुरीशाभ्यां पूर्णं निन्द्यम् इदं वपुः स्थूलम् इत्युच्यते इदमेव शरीरं स्थूलशरीरम् इत्युच्यते यः मोक्षमार्गे वर्तते मुमुक्षुः तेन अवश्यम् अस्य स्थूलशरीरस्य त्यागः कर्तव्यः इत्यंशः जातः अस्य अनुवादम् एकदा कुर्वन्ति वा श्लोकम् एकदा अहं पठामि अनुभवन्त्यः वदन्तु त्वङ्मांसरुधिरस्नायुमेधो मज्जास्थि संकुलं पूर्णं मूत्रपुरीशाभ्यां स्थूलं निन्द्यमिदं वपुः त्वङ्मांसरुधिरस्त्रायुः मेधो मज्जास्थि संकुलं पूर्णं मूत्रपुरीशाभ्यां स्थूलं निन्द्यमिदं वपुः समीचीनम् अस्य शरीरस्य विषये निन्दनं कुर्वन्तः आचार्याः अंशान् पुनः दृढं कुर्वन्तः सन्ति उद्बोधयन्तः सन्ति इदानीं कथम् अस्य स्थूलशरीरस्य उत्पत्तिः जाता इत्यंशं स्मारयन्ति पाठयामि पञ्चीकृतेभ्यो भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा समुत्पन्नमिदं स्थूलं भोगायतनमात्मनः अवस्था जागरस्तस्य स्थूलार्थानुभवो यतः समीचीनम् इति महाप्राणः अस्तु महोदय पञ्चीकृतेभ्यो भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा
समुत्पन्नमिदं स्थूलं भोगायतनमात्मनः अवस्था जागरस्थस्य स्थूलार्थानुभवो यतः इति श्लोकः। अत्र विषयः एकत्र एव निरूपणीयः इति कृत्वा त्रयः अपि पादाः एकस्मिन् इत्युक्तौ षडपि पादाः एकस्मिन्नेव श्लोके मया निरूप्यमाणाः सन्ति। श्लोके यद्यपि चत्वारः पादाः इति भवन्ति, किन्तु अत्र विषयः समग्रं स्थूलशरीरस्य विषये अस्ति इति कृत्वा पङ्क्तित्रयमपि अत्र अहं योजितवान्। पदविभागं कुर्मः। पञ्चीकृतेभ्यः भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा समुत्पन्नम् इदं स्थूलं भोगायतनम् आत्मनः अवस्था जागरः तस्य स्थूलार्थानुभवः यतः इति पदविभागः जातः। अत्र पश्यन्तु, पञ्चीकरणम् इति प्रक्रिया अस्माभिः पूर्वमपि दृष्टा। द्विधा विधाय चैकैकं चतुर्धा प्रथमं पुनः स्वस्वेतरद्वितीयांशैः योजनात् पञ्चपञ्चते इति अस्माभिः एकः अंशः दृष्टः। पूर्वं केवलं सूक्ष्मभूतानां सृष्टिः जायते। पञ्च महाभूतानि यानि सूक्ष्मभूतानि इति कथ्यन्ते तेषामेव सृष्टिः जाता। अनन्तरं तेषां व्यवहारयोग्यता न आसीत्, तत् सम्पादयितुं पञ्चीकरणम् इति प्रक्रिया जाता। किं नाम पञ्चीकरणं? पूर्वतनं किञ्चित् स्मारयामि। सूक्ष्मानि पञ्चभूतानि भवन्ति। तत्र आकाशः, वायुः, अग्निः, जलं, पृथिवी, पञ्चसूपि भूतेषु द्विधा विभागः क्रियते, 50-50% इतिवत्। तत्रापि एकं खण्डं तथैव संस्थाप्य अपरं खण्डं यदस्ति सर्वेषु अपि भूतेषु चतुर्धा विभागं कुर्मः नाम तथा भवति प्रक्रियाया। तदनन्तरम् आकाशस्य स्वकीयम् अर्धभागं परित्यज्य अपरे अर्धभागे विद्यमानान् चतुरः अपि भागान् वायौ, अग्नौ, जले, पृथिव्यां योजयामः। एवं वायोः स्वकीयं 50 भागात्मकं परित्यज्य अवशिष्टं चतुर्थांशं सर्वत्रापि योजयामः। इत्थं पञ्चानामपि भूतानाम् अर्धभागे चतुर्थांशः सर्वत्र योज्यते चेत् तदानीं सर्वैः भूतैः सर्वाण्यपि भूतानि अभिव्याप्तानि भवन्ति। अतः तानि व्यवहारार्थं योग्यानि भवन्ति इत्युच्यते। वयम् इदानीं यद् आकाशं पश्यामः सः मूलभूतः आकाशः न, यस्याः पृथिव्याः उपभोगं कुर्वन्तः स्मः। इयं केवला पृथिवी न, अत्र सर्वत्रापि अन्येषामपि भूतानां मिश्रणं किमित्युच्यते, एकीभावः वर्तते। तथा करणानन्तरमेव अस्माकं स्थूलं शरीरमपि उत्पद्यते। अतः पञ्चीकृतेभ्यः भूतेभ्यः स्थूलेभ्यः तावत्पर्यन्तं तानि भूतानि महाभूतानि सूक्ष्माणि, तन्मात्राणि, अपञ्चीकृतानि इत्यादिभिः शब्दैः निरुच्यन्ते। तथा च तावत्पर्यन्तं पञ्चीकरणप्रक्रियापर्यन्तं यानि भूतानि सूक्ष्माणि आसन् तानि एव पञ्चीकरणप्रक्रियायाः अनन्तरं स्थूलानि इति व्यवह्रियन्ते। तेभ्यः पञ्चीकृतेभ्यः स्थूलेभ्यः भूतेभ्यः चतुर्विध शरीराणि जायन्ते, स्थूलशरीराणि। इदमपि पूर्वम् अस्माभिः दृष्टं। जरायुजम्, अण्डजं, स्वेदजम्, उद्भिज्जम् इति
शरीरस्य विभागः। जरायुजं नाम गर्भाद् यज्जायते। अस्माकं मनुष्याणां सिंहादीनां प्राणिनां सर्वं जन्म अपि साक्षात् गर्भात् जायते। अतः अस्माकं स्थूलशरीरादिकं जरायुजम् इत्युच्यते। सर्पस्य पक्षिणां कुक्कुटस्य इदं सर्वम् अण्डात् जायते, अतः तद् अण्डजं स्थूलशरीरम् इत्युच्यते। अनन्तरं स्वेदः जलांशः यः अवशिष्टः भवति तस्मात् किं भवति, इदं यूका मशकः, यूका नाम हेनु इति यद्वदामः तत्, इदं सर्वं स्वेदात् उत्पद्यते। अतः तादृशं शरीरं सर्वं स्वेदजम् इति वदामः। अन्यत् वृक्षादिकं सस्यादिकं यत् भूमिम् उद्भिद्य बहिरागच्छति तत् शरीरम् उद्भिज्यम् इत्युच्यते। इत्थं चतुर्विध स्थूलशरीरम् उत्पद्यते। इदानीं शरीराणां वैविध्यं दृश्यते। किञ्चित् शरीरं स्थूलं भवति, किञ्चित् शरीरं सूक्ष्मं भवति, कश्चन सम्यक् विद्वान् भवति, कस्यचित् शरीरं न भवति, कश्चन द्रष्टुं सुन्दरः भवति, कश्चित् रूपी भवति। इत्थं विभागः भवति खलु। इदानीं भूतानि समानानि सन्ति, जीवः समानः अस्ति, तर्हि एकस्य अत्यन्तं समीचीनकुले शरीरं लभ्यते, एकस्य अत्यन्तं कनिष्ठे कुले जन्म लभ्यते। यद्यपि इदं सर्वम् अस्माभिः आरोपितमेव, किन्तु आरोपयुक्तमेव शरीरं भिद्यते खलु। कश्चन श्रीमान् जायते, कश्चन दरिद्रः जायते, कश्चन स्फुरद्रूपी जायते, कश्चन तथा न जायते। एवं रूपेण भेदाः किमर्थं सन्ति इति चेत् तत्र इमम् अंशं योजयित्वा ज्ञापयन्ति। पूर्वकर्मणा समुत्पन्नम् अहं सुखयुक्तं शरीरं प्राप्तवान् अस्मिन् जन्मनि इति चेत् किमर्थं, पूर्वस्मिन् जन्मनि धर्मस्य आचरणं कृतं मया, मम सञ्चितेषु कर्मसु पुण्यात्मकानि कर्माणि आसन्, तेभ्यः कर्मभ्यः पुण्यात्मकस्य कर्मस्य फलस्य आरम्भः जातः, अतः उत्कृष्टं शरीरं किञ्चित् लब्धं। तदेव निकृष्टं लब्धं चेत् तदानीम् अन्यत् अवरं कर्म, दुष्टं कर्म, तस्य कर्मणः फलं लभ्यते। इत्थं यत्किञ्चिदपि शरीरं लभ्यते पूर्वकर्माणि अनुसृत्य जायते, पूर्वकर्माणि अनुसृत्य लभ्यते। तदर्थम् एकः श्लोकः प्रसिद्धः, शुभैराप्नोति देवत्वम् अशुभैः नारकीं तनुम्, उभाभ्यां पुण्यपापाभ्यां मानुष्यं लभते अवशः। अत्र किं स्वतन्त्रः नास्ति, अवशः सन् तत्र किं परतन्त्रः कर्मतन्त्रः सन्, यदि अत्यन्तं शुभानि कर्माणि सन्ति तर्हि देवः, विद्याधरः, गन्धर्वः, यक्षः तादृशं शरीरं प्राप्नोति। यदि अशुभानि कर्माणि सन्ति तर्हि मशकः इत्यादि कनीचं जन्म प्राप्नोति। यदि उभयविधानि अपि कर्माणि सन्ति तदानीमेव सः मनुष्यजन्म प्राप्नोति। इत्थं कथं जन्म लभ्यते इत्यादि शास्त्रेषु बहुविधाः विचाराः लभ्यन्ते। प्रकृते किमपेक्षितम् इति चेत् एतादृशं शरीरं लब्धव्यं चेत् इदं सर्वम् अपेक्षितं, तथा क्लेशयुक्तमस्ति इति अंशम् आचार्याः बोधयितुम् इच्छन्ति। किमर्थं क्लेशयुक्तं, क्लेशः यत्र अस्ति इति ज्ञायते वयं तत् त्यजामः। इदं स्थूलशरीरमपि क्लेशेन सम्पादनीयम्, अतः तस्य त्यागः कर्तव्यः इति वक्तुं सर्वविधं निरूपणं कुर्वन्तः सन्ति। पश्यामः, पञ्चीकृतेभ्यः स्थूलेभ्यः भूतेभ्यः पूर्वकर्मणा समुत्पन्नं, पूर्वं यत्कर्म आचरितं तदनुयोगेन, तत्साहाय्येन, तत् प्रेरणया उत्पन्नम् इदम् अस्माकं स्थूलं शरीरम्। इदं किमित्युच्यते इति चेत् भोगायतनम् इत्युच्यते। पश्यन्तु, भोगः इति शब्दस्य अयमेव अर्थः, सुखं दुःखं। सः दुःखस्यापि अनुभवः एव कर्तव्यः, सुखस्यापि अनुभवः एव कर्तव्यः। सुखस्यापि अनुभवः भोगः एव, दुःखस्यापि अनुभवः भोगः एव। इदं कः अनुभवति, केवलं शरीरम् अनुभवति वा इति चेत् नास्ति।
कश्चन मरणं प्राप्तवान् चेत् मृतस्य देहस्य उपरि भवन्तः जलं स्थापयन्ति चेत् शैत्यमपि न भवति, अग्निं स्थापयन्ति चेत् औष्ण्यमपि न भवति। किमर्थं? तत्र केवलं शरीरमस्ति, अतः केवलं शरीरं न अनुभवति तत्सर्वं। तर्हि कः अनुभवति? आत्मा अनुभवति। केवलः आत्मा अनुभवति वा? नास्ति। आत्मा शरीरात् बहिरागतः चेत् सः अनुभोक्तुं न शक्नोति। अतः एकः भोक्ता नाम आत्मापि अपेक्षितः, इन्द्रियाण्यपि अपेक्षन्ते, देहः अपि अपेक्षितः। तत्र प्रधानः भवति देहः। यदि देहः नास्ति तर्हि आत्मना भोगः कर्तुं न शक्यते। अतः शरीरं नाम किम् इति चेत् वयं वदामः भोगायतनं। भोगं प्राप्तुं दुःखस्य वा सुखस्य वा यथा यथं कर्म अस्ति तथा तथा फलं लभ्यते। किन्तु तादृशस्य फलस्य अनुभोगः कर्तव्यश्चेत् एकम् अधिष्ठानम् आलम्बनम् अपेक्षितम्। वयं किञ्चित् क्रीडीमः चेत्, अस्माकम् अकौण्ट् मध्ये धनमस्ति चेत् अथवा अस्माकं सविधे वयं श्रीमन्तः चेत् तदानीं तस्य क्रीडनं कर्तुम् अस्माकं कृते किञ्चित् माध्यमम् अपेक्षितं, धनम् इत्यादिरूपेण तद्वयम् उपयोगं कुर्मः। समानरूपेण अत्रापि आत्मनः अनुभवः लब्धव्यश्चेत् एकं स्थूलशरीरमपेक्षितं। तद्यदि नास्ति उपभोगः कर्तुं न शक्यते। अतः इदं शरीरम् आत्मनः भोगायतनम्। आयतनं नाम आलम्बनम्, अधिष्ठानम्, आधारभूतम् इत्यर्थः। इदं स्थूलशरीरम् आत्मनः अभोगायतनम् इत्युच्यते। तथा च स्थूलेभ्यः पञ्चीकृतेभ्यः भूतेभ्यः पूर्वकर्मणा समुत्पन्नम् इदं स्थूलं शरीरम् आत्मनः भोगायतनं। तस्य अस्य स्थूलशरीरस्य का अवस्था इति चेत् जाग्रदवस्था। पूर्वं यदा शरीराणां विवेकं कृतवान् तदानीम् अयमंशः वक्तव्यः आसीत्। कारणशरीरस्य कालः भवति सुषुप्त्यवस्था, सूक्ष्मशरीरस्य कालः भवति स्वप्नावस्था, एवमेव स्थूलशरीरस्य अवस्था भवति सा जाग्रदवस्था। तथा च वयं जाग्रदवस्थायाः लक्षणमेवमपि वक्तुं शक्नुमः। यस्याम् अवस्थायाम् अथवा यस्मिन् काले स्थूलशरीरेण व्यवहारः भवति आत्मनः, सः कालः जागृत्कालः अथवा सा अवस्था जागृदवस्था। जागरः इति शब्दस्य जागृत् इत्यपि समानमेव। अतः अत्र आचार्याः वदन्ति तस्य स्थूलशरीरस्य अवस्था जागरः। किमर्थं जागृदवस्था अपेक्षिता? यतः स्थूलार्थानाम् अनुभवः। स्थूलाः अर्थाः स्थूलार्थाः पश्यन्तु, स्थूलः अर्थः सूक्ष्मः अर्थः इति द्विधा विभागः। वयं स्वप्नकाले अस्माकमेव चिन्तनानुसारेण बहु किञ्चित् कल्पयामः। एकं बृहत् प्यालेस् कल्पयामः अथवा सम्यक् भोजनादिकं कल्पयामः, अन्यत् किञ्चित् यत्किञ्चित् अस्माकं स्वप्ने आगच्छति तत्सर्वं कल्पयामः एव। तत्सर्वं कल्पितं सूक्ष्मम् इत्युच्यते। सोऽपि विषयः, तस्यापि अनुभवं वयं स्वप्नकाले कुर्मः, सः सूक्ष्मः अर्थः। तस्य किं बाह्यम् आलम्बनं न भवति। लौकिकस्तु यः पदार्थः अस्ति शब्दस्पर्शरूपरसगन्धात्मकः, अयं तु स्थूलः इत्युच्यते। एतेषाम् अनुभवं वयं जाग्रत्काले प्राप्नुमः। अतः स्थूलशरीरस्य अवस्था नाम का इति चेत् सा जाग्रदवस्था। अतः अत्र आचार्याः वदन्ति तस्य अवस्था जागरः, यतः स्थूलार्थानाम् अनुभवः भवति। भवति इति शब्दः अस्माभिः अर्थकाले योजयितुं शक्यते। अन्ततो गत्वा समग्रस्य श्लोकस्य कः अभिप्रायः इति चेत् पञ्चीकरणप्रक्रियायाः अनन्तरं स्थूलेभ्यः पञ्चीकृतेभ्यः भूतेभ्यः स्वस्वकर्मानुसारेण व्याघ्रः, मशकः, कीटः, दगुंशुः यथा यथं कर्म भवति तथा तथा शरीरं लभ्यते। अत्रापि कीदृशं कीदृशं शरीरं भवति इत्यत्र एकं
छान्दोग्योपनिषदः मन्त्रमेकदा स्मारयामि। तैः व्याघ्रो वा सिंहो वा वृको वा वराहो वा कीटो वा पतङ्गो वा दंशो वा मशको वा यद्यद्भवन्ति तथा भवन्ति इति छान्दोग्योपनिषदि एकः मन्त्रः। तथा मन्त्रं दृष्ट्वा ज्ञायते कति विधानि शरीराणि सन्ति। तद्रूपेण शरीरं लभ्यते। तच्च शरीरं किमर्थं भवति? जागृतावस्थायां स्थूलाः ये पदार्थाः सन्ति। अत्र माण्डूक्योपनिषदि बाह्यानां पदार्थानां कृते द्वयकालाः इत्यपि शब्दः प्रयुज्यते। संज्ञा अस्ति इति ज्ञापनार्थम् उक्तवान्। तादृशानां पदार्थानाम् अनुभवार्थं जागृत्कालः अपेक्षितः। जागृत्काले वर्तमानः अयं देहः स्थूलः इति व्यवह्रियते इति अनेन श्लोकेन विवक्षितः अंशः। योजनां पठामि एकदा। पञ्चीकृतेभ्यः स्थूलेभ्यः भूतेभ्यः पूर्वकर्मणा समुत्पन्नम् इदं स्थूलम् आत्मनः भोगाय अभोगायुतनं तस्य जागरः अवस्था यतः स्थूलार्थानुभवः भवति इति अस्य श्लोकस्य अभिप्रायः। एकदा पठामि। पञ्चीकृतेभ्यो भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा समुत्पन्नमिदं स्थूलं भोगायतनमात्मनः अवस्था जागरस्तस्य स्थूलार्थानुभवो यतः इति श्लोकः। महोदय एकदा अनुवदन्ति वा श्लोकम्? महोदय। पञ्चीकृतेभ्यो भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा समुत्पन्नमिदं स्थूलं भोगायतनमात्मनः अवस्था जागरस्तस्य स्थूलार्थानुभवो यतः। समीचीनम्। अग्रिमं श्लोकं प्रविशामः। बाह्येन्द्रियैः स्थूलपदार्थसेवाम् बाह्येन्द्रियैः स्थूलपदार्थसेवाम् स्रक्चन्दनस्त्र्यादिविचित्ररूपाम् स्रक्चन्दनस्त्र्यादिविचित्ररूपाम् करोति जीवः स्वयमेतदात्मना करोति जीवः स्वयमेतदात्मना तस्मात् प्रशस्तिर्वपुषोऽस्य जागरे तस्मात् प्रशस्तिर्वपुषोऽस्य जागरे। समीचीनम्। बाह्येन्द्रियैः स्थूलपदार्थसेवाम् स्रक्चन्दनस्त्र्यादिविचित्ररूपाम् करोति जीवः स्वयमेतदात्मना तस्मात् प्रशस्तिर्वपुषोऽस्य जागरे। किमर्थं स्थूलः देहः सर्वैः इष्यते? सर्वेपि अस्य स्थूलशरीरस्य चिन्तनं किमर्थं कुर्वन्ति? अस्य संरक्षणार्थं किमर्थं प्रयत्नं कुर्वन्ति इत्यत्र किं रहस्यम् अथवा कः हेतुः इति आचार्याः वदन्ति अस्मिन् श्लोके। आदौ पदविभागं पश्यामः। बाह्येन्द्रियैः स्थूलपदार्थसेवां स्रक्चन्दनस्त्र्यादिविचित्ररूपां करोति जीवः स्वयं एतत् आत्मना तस्मात् प्रशस्तिः वपुषः अस्य जागरे इति पदविभागः। पश्यन्तु, जीवः स्वयमेव इदं करोति इति एकवाक्येन उच्यते आचार्यैः। किं करोति? स्थूलपदार्थसेवां करोति। स्थूलाः पदार्थाः के इति एतावता उक्तम्। अग्रिमे श्लोके तदुच्यते, सः अंशः उच्यते के ते स्थूलाः पदार्थाः इति। शब्दस्पर्शरूपरसगन्धाः इत्यादिकम्। अत्रापि अस्मिन् श्लोके अग्रे अस्ति, विशेषणस्थाने वर्तते। स्रक्चन्दनस्त्र्यादिविचित्ररूपा। पश्यन्तु, स्रक् इति शब्दस्य माला इत्यर्थः। सा माला सुवर्णमाला अपि स्यात् अथवा पुष्पाणां माला अपि भवितुमर्हति, या कापि माला। यत् माला इत्येतत् उपलक्षणम्।
आभरणादिकं यद् अलङ्कारं जनयति, अलङ्कारं लोके दर्शयति, तादृशाः सर्वेऽपि पदार्थाः स्रक् इति शब्देन विवक्षिताः। चन्दनं, चन्दनं नाम सुगन्धः, श्रीगन्धः, सेण्ट् इत्यादि पदार्थाः। स्त्री इति अन्यः शब्दः, इत्थं स्त्री पुरुष एते सर्वेपि लौकिकाः बाह्याः स्थूलपदार्थाः। एतेषां सेवनं करोति, सेवनं करोति इत्युक्ते तदनुभवं प्राप्नोति, तैः सह संयुक्तः भवति, मालां धरति, किं सुगन्धादिकं लेपयति, विवाहं करोति इति सर्वाः अपि प्रक्रियाः। इदं सर्वं कः करोति? जीवः स्वयमेव करोति। परमात्मा एवं करोतु इति न निर्दिशति, स्वयमेव जीवः विचित्ररूपां पश्यन्तु। अत्र कापि समाना युक्तिः इति नास्ति। तत्तत् कर्मानुसारेण अथवा तत्तत् मनोपूर्वकं सा व्यक्तिः तत्तत् कार्यं करोति। किन्तु कथं करोति? बहिः ये पदार्थाः सन्ति, स्थूलाः पदार्थाः, तेषां सेवनं कथं करोति इति चेत् तदर्थं बाह्यानि इन्द्रियाणि अपेक्षितानि। द्रष्टुं, रूपं द्रष्टुं चक्षुः अपेक्षितं, गन्धस्य आघ्राणनं कर्तुं नासिका अपेक्षिता, रसस्य सेवनार्थं जिह्वा अपेक्षिता, स्पर्शः, शीतः उष्णः इदं सर्वम् अनुभोक्तुं त्वगिन्द्रियं, चर्म अपेक्षितं, शब्दान् श्रोतुम् अस्माकं कृते श्रोत्रेन्द्रियम् अपेक्षितम्। इत्थं बाह्याः ये पदार्थाः सन्ति तेषाम् अनुभवं कर्तुम् अस्माकं कृते बाह्यानि इन्द्रियाणि अपेक्षितानि। तथा जीवः बाह्यैः इन्द्रियैः, बाह्येन्द्रियैः स्रक्, चन्दन, स्त्री इत्यादि विचित्ररूपां स्थूलपदार्थसेवाम् एतदात्मना स्वयं करोति। एतदात्मना नाम अत्र एतदात्मना इति एकः शब्दः। एतदात्मना नाम जीवरूपेण, भोक्तृरूपेण, भोक्तृत्वमिति किञ्चित् कल्पितं लोके, तेन रूपेण सः भोक्तृरूपेण स्वयमेव करोति। प्रेरकः कश्चन नास्ति, स्वयमेव जीवः तत्र तत्तत् कर्मानुसारेण करोति। तस्मात् यतः अयं जीवः बाह्यानि इन्द्रियाणि अपेक्ष्य बाह्यस्य पदार्थस्य सेवां करोति, स्वीकरोति, बाह्यान् विषयान् अनुभुङ्क्ते, उपभुङ्क्ते, अतः इदं शरीरं तस्य कृते अत्यन्तं प्रशस्तं भवति। वयं यत्किञ्चित् कार्यं कुर्मः चेत् तत्र यदस्माकं कृते साहाय्यं करोति तत्र अस्माकम् इच्छा भवति। इदानीम् अस्माकं कृते अपेक्षितम् इत्युक्तौ लोके वर्तते बाह्यानां वस्तूनां स्वीकारः, अनुभवः। तर्हि तत्कर्तुं साहाय्यं करोति बाह्यं स्थूलं शरीरम्। अतः सर्वेपि मनुष्याः, सर्वेपि जन्तवः बाह्यं लौकिकं शरीरमेव प्रशंसं कुर्वन्ति। इदमस्ति चेदेव सर्वं चलति, अथवा अस्य रक्षणार्थमेव सर्वविधोऽपि प्रयत्नः कर्तव्यः इति सर्वेषां प्रवृत्तिः भवति। किमर्थं प्रवृत्तिः भवति इति इदं वदन्ति, युक्तिमुक्तवन्तः। यतः स्थूलानां पदार्थानां सेवां कर्तुं, तैः सह तेषाम् अनुभवं कर्तुम् अस्माकं कृते बाह्येन्द्रियाणि अपेक्षितानि। बाह्येन्द्रियाणाम् उपयोगं कर्तुं स्थूलशरीरम् अपेक्षितम्। अन्ततो गत्वा विषयासक्तिः अस्मासु अस्ति इति कृत्वा विषयाणाम् उपभोगं वयं प्राप्तुम् इच्छामः इति कृत्वा अस्य स्थूलशरीरस्य जाग्रदवस्थायां, जाग्रत्काले एव प्रशंसा भवति, प्रशस्तिर्भवति, अथवा सर्वैः आदरः क्रियते। तत् संरक्षणार्थमेव इदं जीवः इत्युक्तौ मनुष्यः, जन्तुः, प्राणी सर्वोऽपि एवं प्रवर्तते। सर्वेषामपि जाग्रत्काले स्थूलशरीरस्य विषये आसक्तिः किमर्थं भवति चेत् स्थूलानां पदार्थानाम् उपभोगं कर्तुम् इच्छन्ति जनाः। अतः अस्य स्थूलशरीरस्य, वपुषः इति शब्दस्य शरीरस्य इत्यर्थः। वपुः नाम शरीरं, वपुषः नाम शरीरस्य, षष्ठी विभक्ति एकवचनम्। अस्य वपुषः
जागरे जागरः नाम जागृतावस्था जागृतावस्थायां प्रशस्तिः वर्तते प्रशंसा भवति सर्वेषाम् आदरः अत्र भवति इति विवक्षितः अंशः वर्तते योजनां पठामि एकदा जीवः यः उपभोक्ता वर्तते सः बाह्येन्द्रियैः स्रक्चन्दन स्त्रियादि विचित्ररूपां स्थूलपदार्थसेवाम् एतदात्मना स्वयं करोति तस्मात् अस्य वपुषः जागरे प्रशस्तिः वर्तते प्रशस्तिः नाम प्राशस्त्यम् आदरः स्थूलशरीरस्य उपरि अतः एव आदरः यतः अनेन स्थूलपदार्थानाम् उपभोगः कर्तुं शक्यते इति कृत्वा इत्येतावत् इति स्थूलशरीरस्य रक्षणार्थं किमर्थं जनाः प्रवर्तन्ते जन्तूनां किमर्थम् आसक्तिः इत्यंशः स्पष्टीकृतः श्लोकः एकदा पुनः पठ्यते बाह्येन्द्रियै स्थूलपदार्थसेवां स्रक्चन्दनस्त्र्यादिविचित्ररूपां करोति जीवः स्वयमेतदात्मना तस्मात् प्रशस्तिर्वपुषोऽस्य जागरे पठन्तु बाह्येन्द्रियै स्थूलपदार्थसेवां स्रक्चन्दनस्यादिविचित्ररूपां करोति जीवः स्वयमेतदात्मना तस्मात् प्रशस्तिर्वपुषोऽस्य जागरे। समीचीनम् अग्रिमं पाठयामि सर्वोऽपि बाह्यसंसारः सर्वोऽपि बाह्यसंसारः पुरुषस्य यदाश्रयः पुरुषस्य यदाश्रयः विद्धि देहमिद कष्टं भवति चेत् क्लेशः नास्ति महोदय अहं वदामि विद्धि देहमिदं स्थूलम् विद्धि देहमिदं स्थूलम् गृहवद्गृहमेधिनः गृहवद्गृहमेधिनः। समीचीनम् सर्वोऽपि बाह्यसंसारः पुरुषस्य यदाश्रयः विद्धि देहमिदं स्थूलं गृहवद्गृहमेधिनः पदविभागं करोमि सर्वः अपि बाह्यसंसारः पुरुषस्य यत् आश्रयः विद्धि देहम् इदं स्थूलं गृहवत् गृहमेधिनः एतावत्पर्यन्तं स्थूलशरीरस्य निरूपणं कृतवन्तः इदं त्यक्तव्यम् इत्यपि अंशः आचार्यैः स्पष्टीकृतः कथं चिन्तनेन अस्मात् शरीरात् अस्माकं मोहः बहिरागन्तुं शक्यते इति वक्तुम् एकं क्रमम् आचार्याः अत्र निर्दिशन्ति एकः गृहमेधी वर्तते गृहमेधी नाम गृहस्थ यः संसारस्य यजमानः इति वक्तुं शक्नुमः सः एकस्मिन् गृहे भवति चेत् गृहे अहम् अस्मि इति भावयति सर्वोपि भावयति गृहम् एव अहम् इति चिन्तयति वा नास्ति गृहम् अन्यत् अहम् अन्यः गृहे अहमस्मि अहमेकः गृहस्थः गृहे तिष्ठति इति गृहस्थः गृहम् अहमेव वा इति चेत् न गृहं मत्तः अन्यदेव तर्हि तत्र मम उपरि यथा आशा अस्ति तथा आशा न भवति इदानीं गृहे अग्निः आगच्छति इति चिन्तयामः गृहे सम्यक् सर्वत्रापि वह्निः आगतः आदौ गृहस्य रक्षणार्थं प्रयत्नं कुर्मः वा स्वस्य शरीरस्य रक्षणार्थं प्रयत्नं कुर्मः वा इति चेत् अवश्यम् अस्माकं शरीरस्य रक्षणार्थं प्रयत्नं कुर्मः यतः गृहापेक्षया शरीरं मुख्यं गृहं गृहमेव मम आश्रयस्थानं यद्यपि किन्तु तदपेक्षया मुख्यमस्ति मम शरीरम् अहं मम रक्षणम् आदौ कृत्वा अनन्तरं बहिरागत्य गृहस्य रक्षणार्थम् अहं प्रयत्नं करोमि किन्तु एतावत् गृहस्य रक्षणम् अवश्यं क्रियते सर्वैः किन्तु गृहापेक्षया शरीरं भिन्नं शरीरम् इम्पार्टेण्ट् प्रधानं भवति अस्माकं कृते अतः
शरीरापेक्षया किञ्चित् प्राशस्त्यं न्यूनं भवति गृहस्य कृते। एवमेव इदं शरीरमपि एकं गृहमिति चिन्तयतु। आत्मा अत्र अधिपः, आत्मा एव एकः गृहस्थः। इदं शरीरमेव एकं गृहम्। अस्मिन् गृहे भवान् आगत्य स्थित्वा गच्छति। इदं शरीरं भवतः कृते एकम् आधारभूतम्, एकं गेस्ट हौस्। अत्र वयम् आगत्य अग्रे गच्छामः, तथा चिन्तयतु इति अंशः आचार्यैः वक्तुमिष्यते। पश्यन्तु, सर्वः अपि बाह्यसंसारः, बाह्यसंसारः यत्किञ्चिदपि अस्ति, समग्रः प्रपञ्चः स्यात्, तत्सर्वमपि पुरुषस्य यः आश्रयः, पुरुषस्य यत् सर्वः अपि बाह्यसंसारः वर्तते। यत् इत्युक्तौ पुरुषः यत्किञ्चिदपि व्यवहारं करोति बहिः जाग्रदवस्थायां स्थूलशरीरम् आश्रित्य एव करोति। संसारः इत्यनेन क्रियाकरणम्, आहारस्वीकारः, समग्रापि अस्माकं लौकिकः व्यवहारः संसारः इति शब्देन अत्र विवक्षितः। एकस्य पुरुषस्य सर्वः अपि बाह्यसंसारः यदाश्रयः, किमाश्रित्य तिष्ठति? इदं स्थूलशरीरमाश्रित्य तिष्ठति। इदं स्थूलदेहम्, इदं स्थूलशरीरं जानातु, विद्धि इति शब्दस्य जानातु इत्यर्थः। शरीरं किमिति जानातु इति चेत् गृहमेधिनः गृहवत् विद्धि। यथा एकस्य गृहमेधिनः, गृहे वर्तमानस्य यजमानस्य गृहं तस्मात् अन्यद् भवति, तद्वत् इदं शरीरमपि भवान् इति न चिन्तयतु, भवतः आश्रयभूतम् एकं गृहम् इति वत् चिन्तयतु। किमर्थमिदं चिन्तनं कर्तव्यमिति चेत्, यथा गृहम् अहमेव इति न चिन्तयामि, गृहापेक्षया मां पृथगेव चिन्तयित्वा मम स्वरूपस्य रक्षणे एव अहं सर्वदा प्रयत्नं करोमि, तद्वत् आत्मा अपि आत्मा एव अहं, मम स्वरूपम् अन्य देहः न इति यदि जानाति, अयं देहः गृहवदेव मम कृते आश्रयस्थानमिति यदि जानीमः, तदानीम् अस्य अत्यन्तं प्राधान्यम् अस्माकं कृते न भवति इति ज्ञापयितुम् आचार्याः एकम् उदाहरणं दर्शयन्तः। यथा एकस्य गृहमेधिनः, पुनः स्पष्टं करोमि, गृहमेधी शब्दस्य गृहस्थः इत्यर्थः, तावदेव। गृहमेधिनः गृहवत्, गृहमेधिनः कृते यथा गृहं तद्वत् इदं स्थूलं देहं विद्धि, जानातु। किं स्थूलं शरीरं? यत् स्थूलं शरीरं एकस्य पुरुषस्य समग्रबाह्यसंसारं प्रति आश्रयस्थानं वर्तते। वयं बाह्य स्थूलशरीरं त्यक्त्वा अन्य किमपि कर्तुं न शक्नुमः। स्थूलशरीरम् आदाय एव समग्रम् अस्माकं लौकिकं व्यवहारं संसाधयितुं शक्नुमः। अतः समग्रस्य बाह्यसंसारस्य आश्रयभूतम् इदं देहं गृहवत् चिन्तयतु, तदानीं क्रमेण त्यागार्थं प्रयत्नः कर्तुं शक्यते इति आचार्यैः विवक्षितः अंशः वर्तते। पुनः योजनां कथयामि। पुरुषस्य सर्वः अपि बाह्यसंसारः यदाश्रयः, इदं स्थूलं देहं गृहमेधिनः गृहवत् विद्धि इति योजना। पुनः श्लोकः पठ्यते। सर्वोऽपि बाह्यसंसारः पुरुषस्य यदाश्रयः विद्धि देहमिदं स्थूलं गृहवद्गृहमेधिनः। पठन्ति वा? सर्वोऽपि बाह्यसंसारः पुरुषस्य यदाश्रयः विद्धि देहमिदं स्थूलं गृहवद्गृहमेधिनः। समीचीनम्। एतावत्पर्यन्तं स्थूलशरीरस्य वर्णनम् आचार्याः कृतवन्तः। अग्रे संसारस्य निन्दनात्मकं कार्यम् अग्रिमैः श्लोकैः अनुवर्तते, तद्वयम् अग्रिमासु कक्षासु अवलोकयामः। मङ्गलं करोमि। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। केऽपि प्रश्नाः सन्ति चेत् पृच्छन्तु। आम्, पृच्छन्तु।
धन्यवादः आचार्य। हा। अन्नस्य मध्यमसूक्ष्मभागः कथं परिणमते? तत्र अन्नस्य स्थविष्ठः भागः इत्युक्तौ स्थूलतमः भागः पुरीशरूपेण, पुरीशं नाम मलरूपेण देहात् बहिर्गच्छति। आम्। मध्यमः भागः मांसं भवति। यः कनिष्ठः भागः लघुभूतः सारात्मकः भागः भवति सः मनरूपेण अन्तःकरणरूपेण परिणमते। अस्तु आचार्य। जलस्य तज्जानामि, तत् श्रुतम्। पुनः तत्र एतदात्मना इति भवति खलु? एतदात्मना नाम जीवरूपेण अथवा स्थूलशरीराभिमानी जीवो वा? एवमेव, जीवः नाम स एव स्थूलशरीराभिमानी जीवः, वैश्वानरः अथवा विश्वः इति यत् कथ्यते सः। आम् आम्, पूर्वं तादृशप्रयोगः दृष्टः। सत्यं सत्यं, समीचीनं, तथैव। धन्यवादः आचार्य। अस्तु अस्तु।